ఓం స్వర్ణాకర్షణ భైరవాయ నమః. ఈ మంత్రం మొదటి నుండి చివరి వరకు ధనం, ధాన్యం, స్వర్ణం ఆకర్షించే శక్తి కలిగి ఉంటుంది. ఇది జపం చేయడం మొదలుపెట్టిన లేదా వింటున్న 5 నిమిషాలలోనే మైండ్, ఎనర్జీ ఫీల్డ్ ధనాన్ని ఆకర్షించే పరిస్థితికి చేరుకుంటాయి. అన్ని వైపులా శ్రేయస్సు పెరిగేలాగా దివ్య తరంగాల్ని సృష్టిస్తుంది ఈ మంత్రం. వస్య వస్య కురు కురు అంటే శత్రువుల యొక్క దుష్ట ప్రయత్నాల్ని, ఈర్ష్య మరియు చెడు దృష్టి వీటన్నిటినీ బలహీనపరుస్తుంది. మీ చుట్టూ రక్షణ కవచం ఏర్పాటు చేస్తుంది. స్వర్ణం దేహి దేహి అంటే శబ్ద తరంగాలు బంగారం, ఆస్తి, విలువైన వస్తువులను ఆకర్షించే శక్తిని పెంచుతాయి. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే స్వర్ణాకర్షణ భైరవాయ ధనధాన్య వృత్తికరాయ చ శీఘ్రం ధనం ధాన్యం స్వర్ణం దేహి దేహి వస్య వస్య కురు కురు స్వాహా. ఓం నమో భగవతే
स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च
शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृद्धिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि
वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा।
ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय
धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं
स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा।
ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय
धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं
स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा। ॐ नमो भगवते स्वर्णाकर्षणभैरवाय धनधान्यवृत्तिकराय च शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा।